मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्त कौमुदीयं विरच्यते। अत्र इदानीं रोरि इति सूत्रम् आरब्धम्। एवं खलु, रोरि इति सूत्रम् आरम्भणीयं वर्तते। यद्यपि प्रातःकाले तं प्रति उक्तवान् अहं, तत्र पश्यन्तु, रोरि इत्यस्ति। रोरि इति सूत्रस्य रेफस्य रेफे परे लोपः स्यात् इति। रेपस्य रेपे परे अत्र रः इति षष्ट्यन्तं पदं वर्तते। ऋरौ रः इति पद तत्र शब्दः भवति। तथा च तत्र षष्ट्यन्तं पदं वर्तते इति कृत्वा तत्र किं भवति, रः इति। एवमेव तत्रैव किं भवति, रः रि इति सप्तम्यन्तं पदं द्विपदात्मकं सूत्रं वर्तते। अत्र यद्यपि वयं डोडे लोपः इति किञ्चित् सूत्रं वर्तते, उत्तरत्र आगमिष्यति। तत्र डोडे लोपः इति सूत्रात् लोपः इति पदम् अनुवृत्तं वर्तते। तथा च सूत्रार्थः एवं लभ्यते, रेफस्य रेफे परे लोपः स्यात् इति। तत्र उदाहरणं पश्यन्तु। तत्र पुनर्रमते इत्यस्ति। पुनर्रमते इत्यवस्थायाम् अत्र किं भवति इत्युक्ते, पुनर् इत्यत्र रेपः विद्यते, ततः परे पुनः रेपः, रमते इत्यत्रापि रेपः विद्यते। तथा च तत्र किं भवति इत्युक्ते, रेफस्य रेफे परे लोपः, अर्थात् पूर्वस्य लोपः। परे विद्यमाने सति पूर्वस्य, कुतः तस्मिन् इति निर्दिष्टे पूर्वस्य इति। रि इति पञ्चमी, तत्र सप्तमी वर्तते। अतः सप्तमी निर्देशेन विधीयमानं कार्यं वर्णान्तरेण व्यवहितस्य पूर्वस्य भवति। अतः पूर्वस्य रेफस्य लोपः भवति। तदा लोपः यदा भवति पुनरमते इति भवति। पुनरमते इत्यवस्थायाम् अत्र इदं सूत्रं प्रवर्तते। इदानीं ढ्रलोपे पूर्वस्य दीर्घोणः इति सूत्रं। ढ्रलोपे पूर्वस्य दीर्घः अणः इति चतुष्पदात्मकं सूत्रं वर्तते। अत्र ढ्रलोपे परे पूर्वस्य अणः दीर्घविधायकम् इदं सूत्रं वर्तते। अत्र ढरेपौ लोपयतीति, तथा च तस्मिन् वर्णे अर्थात् डकारे रेपात्मके परे पूर्वस्य अणः दीर्घः स्यात् इति सूत्रार्थः सम्पद्यते। कथमेषः अर्थः जातः, अयम् उचितः वा अनुचितः वा इति तत्र पश्यामः। एवं पदच्छेदः भवति। ढ्रलोपे पूर्वस्य दीर्घः अणः इति पदच्छेदः। चत्वारि पदानि सन्ति। तत्र ढ्रलोपे इति सप्तम्यन्तं पदं, पूर्वस्य इति षष्ट्यन्तं पदम्, एवमेव अणः इति षष्ट्यन्तं पदं, दीर्घः इति प्रथमान्तं पदं विद्यते। तत्र ढ्रलोपे इत्यत्र विग्रहवाक्यम् एवं भवति, ढ च ऋश्च ड्रौ, ढ च ऋ च ड्रौ इति। ड्रयोः लोपः यस्मिन् सः ड्रलोपः, ड्रयोः लोपः यस्मिन् सः ड्रलोपः, तस्मिन् ड्रलोपे इति। एवं तथा च अत्र अयं व्यधिकरणबहुव्रीहिसमासः इति कथ्यते। बहुव्रीहिसमासे द्वैविध्यं वर्तते। व्यधिकरणबहुव्रीहिसमासः इति, समानाधिकरणबहुव्रीहिसमासः इति। कः व्यधिकरणः, कः समानाधिकरणः इति चेत्, यत्र पदद्वयस्य समासः भवति तत्र पदद्वयमपि समानविभक्तिकपदद्वयं भवति चेत् तत्र समानाधिकरणबहुव्रीहिः इति कथ्यते। उदाहरणार्थं पीताम्बरः इति वदामः। पीताम्बरः इत्यत्र कथं विग्रहवाक्यं, पीतम् अम्बरं यस्य सः पीताम्बरः इति वदन्।
तथा च तत्र पीतम् इति प्रथमान्तं पदं वर्तते, अम्बरम् इत्यपि प्रथमान्तं पदं वर्तते। तथा च अनयोः समासः भवति इति कृत्वा समानविभक्तिकयोः समासः बहुव्रीहिसमासः भवति चेत् समानाधिकरणबहुव्रीहिः इति कथ्यते। इदानीं व्यधिकरणबहुव्रीहिसमासस्य उदाहरणं भवति कोदण्डपाणिः रामः इति वदामः। कोदण्डपाणि अथवा चक्रपाणिः कृष्णः इति। तत्र कोदण्डपाणिः इत्यस्य विग्रहवाक्यं कथं भवति? कोदण्डं पाणौ यस्य सः कोदण्डपा। तत्र कोदण्डम् इति प्रथमान्तं पदं, तथा च पाणौ इति सप्तम्यन्तं पदं विद्यते। एवमेव चक्रं पाणौ यस्य सः चक्रपाणिः इति भवति। तथा च तत्र चक्र इति पदं प्रथमान्तं वर्तते, पाणौ इति पदं सप्तम्यन्तं विद्यते। तथा च समानविभक्तिकत्वं नास्ति अनयोः पदयोः। अतः अयं समासः व्यधिकरणबहुव्रीहिसमासः इति कथ्यते। अवगतं वा? अयं व्यधिकरणबहुव्रीहिसमासः इति कथ्यते। एवमेव सर्वत्र मणिकण्ठः इति वदामः। मणिकण्ठः इत्युक्ते मणिः कण्ठे यस्य सः। इदानीं सर्वेपि अय्यप्पमाला इति धारयन्ति खलु, अय्यप्पमालां तत्र कण्ठे मालां धारयन्ति, तथा च मणिः भवति तत्र। तथा च तत्र मणिः कण्ठे यस्य सः मणिकण्ठः इति कथयामः। तत् व्यधिकरणबहुव्रीहिसमासः इति कथ्यते। एवञ्च एवमपि समासं कर्तुं शक्नुमः। अनेन कः अर्थः लभ्यते इत्युक्ते ढकार रेफौ लोपः, ड्रयोः लोपः, ड्रयोः इति तत्र षष्ठी विभक्तिः, लोपः इति प्रथमा विभक्तिः। तथा च ड्रयोः लोपः यस्मिन् सः इति बहुव्रीहिसमासः, अतः व्यधिकरणबहुव्रीहिसमासः इति कथ्यते। तथा च अत्र सूत्रार्थः कथं भवति? इदानीं ड्रयोः लोपः यस्मिन्, अर्थात् पूर्वे विद्यमान ढकारस्य एवं रेपस्य च लोपः भवति यस्मिन् परे अथवा ययोः परे, यस्मिन् सः ड्रलोपे इति। तथा च यस्मिन् परे लोपः भवति इत्युक्ते तत् लोपस्य निमित्तं परे भवितव्यं, पूर्वस्य लोपः भवति इति भवति सूत्रार्थः। तथा च एवमपि वक्तुं शक्यते, अन्यरीत्या अपि व्याख्यानं कर्तुं शक्यते। कथमित्युक्ते तत्र ढकार, तत्र ढ च रश्च ड्रौ, अनन्तरं ड्रौ लोपयति इति ड्रलोपः इति। यद्यपि अत्र कौमुदीकारः एवमेव कृतवान्, ड्रौ लोपयति इति ड्रलोपः इति, तस्मिन् इति। लोपयति इति निजन्तप्रयोगः वर्तते। इदानीं मणिमञ्जर्याम् आगच्छति ध्वस्तकर्णां विगोणाञ्च कारयामास राक्षसीम् इति। तत्र ध्वस्तकर्णां विगोणाञ्च कारयामास इत्युक्ते तत्र कर्णस्य ध्वंसः भवति। तस्य कारणं किं? तस्य कर्ता कः इत्युक्ते कर्ता तावत् लक्ष्मणः, कारयिता तावत् कः? निमित्तं कः? रामः निमित्तकर्ता भवति, लक्ष्मणः कर्ता भवति, साक्षात् कर्ता भवति। तथा च तद्वत् अत्रापि लोपयति इत्युक्ते ड्रौ लोपयति, ड्रौ लोपयति इत्युक्ते ढकारस्य रेपस्य च लोपं करोति, तादृश वर्णः इत्यर्थः। तथा च ड्रलोपे इत्युक्ते तादृश ढकारस्य लोपनिमित्तं ढकारे परे, रेपस्य लोपनिमित्तं रेफे परे इति सूत्रार्थः सम्पद्यते। तदेव इदानीं सूत्रार्थे कथयति सः। तत्र किमित्युक्ते ढरेपौ लोपयति इति तथा इत्युक्ते ड्रलोपः, तस्मिन् ड्रलोपे इति भवति। तस्मिन् वर्णे, अर्थात तस्मिन् वर्णे परे, अर्थात ढकारे रेपात्मके परे पूर्वस्य इति सूत्रे वर्तते, अणः इति सूत्रे वर्तते, दीर्घः स्यात्, दीर्घः भवति इति सूत्रार्थः सम्पद्यते इत्यभिप्रायः। अवगतं भोः? अवगतं वा?
हा तथा च अत्र इदानीम् उदाहरणं पश्यामः। तत्र पुनर्रमते इत्यासीत्, तत्र रोरि इति सूत्रेण रेपस्य रेपे परे लोपः भवति, तथा च लोपे सति किं भवति, तदा पुनरमते इति। तथा च यदा रेपलोपनिमित्तं परे भवति चेत् तदा पूर्वस्य अणः दीर्घः भवति। अत्र रेपलोपनिमित्तं नाम रमते इत्यत्र विद्यमानरेपः रेपलोपनिमित्तरेपः वर्तते। तस्मिन् परे पूर्वस्य अणः पुनः इत्यत्र नकारोत्तर अकारस्य अणः दीर्घः भवति। तथा च दीर्घः भवति चेत् पुनारमते इति सूत्रम् इति रूपं भवति। एवमेव हरिरम्यः हरिस् रम्यः, हरिस् इत्यत्र ऋत्वं भवति, हरिर्रम्यः। अनन्तरं रोरि इति सूत्रेण लोपः भवति, तदा रेपस्य लोपनिमित्ते रेफे परे पूर्वस्य अणः दीर्घः, अतः हरि इत्यत्र इकारस्य दीर्घः भवति चेत् हरिरम्यः इति भवति। एवमेव शम्भुराजते, शम्भुस् शम्भुर् तथा लोपः भवति, शम्भु अणः दीर्घः भवति चेत् शम्भुराजते इति रूपं सिद्ध्यति इत्यर्थः। अत्र अयं प्रश्नः भवति, भोः कः इत्युक्ते ढ्रलोपे पूर्वस्य दीर्घोणः इति सूत्रे एका जिज्ञासा। इदानीम् अत्र दीर्घपदेन दीर्घः विधीयते, दीर्घ इति पदम् उक्त्वा दीर्घः अनेन सूत्रेण विधीयते, एवं खलु। अनेन सूत्रेण दीर्घः इति पदम् उक्त्वा दीर्घः विधीयते। तथा च तत्र काचन परिभाषा वर्तते, अर्थात् परिभाषा सूत्रं किञ्चित् वर्तते। तत्र अचश्च इति सूत्रं वर्तते। अचश्च इति परिभाषा सूत्रेषु द्वितीयं सूत्रमिति मन्ये। इको गुणवृद्धि अनन्तरम् अचश्च इति सूत्रमिति मन्ये परिभाषा प्रकरणे। तत्र अचश्च इति सूत्रे किं वक्ति, ह्रस्वदीर्घप्लुतशब्दैः यत्र अच् विधीयते तत्र अचः इति षष्ट्यन्तं पदम् उपतिष्ठते इति। तथा च अत्र दीर्घ इति पदस्य उच्चारणं कृत्वा दीर्घः विधीयते। तथा च यत्र दीर्घः विधीयते तत्र अनेन सूत्रेण तत्र किं भवति इत्युक्ते अनेनैव सूत्रेण तत्र अचः इति लभ्यते। तथा च अचः दीर्घः स्यादिति अनेनैव लब्धे। एवञ्च अचः दीर्घः इत्युक्ते तत्र किं भवति, अचः इत्युक्ते न तु हल्वर्णानां दीर्घः वर्तते, हल्वर्णेषु ह्रस्वदीर्घप्लुतप्रभेदाः एव न सन्ति। तथा च तत्र अचः इत्युक्ते अज्वर्णेषु सर्वेष्वपि वर्णेषु दीर्घः भवति इति सम्पद्यते। किमर्थं पुनः सूत्रे अणः इति पदं दत्तं वर्तते, अचश्च इति सूत्रेणैव लब्धे पुनः अणः इति सूत्रे पदं दत्तं चेत् तद् गौरवं खलु इति चेत् तत्र वक्ति, भोः अत्र तृडः वृडः इत्यस्ति, पश्यन्तु तत्र अणः किं तृडः वृडः इति। अत्र यदि वयम् अणः इति न ददामः, पूर्वस्य अणः इति न वदामः, तर्हि किं स्यात्, अर्थात् तृडः वृडः इत्यत्रापि अर्थात् वृः उद्यमने त्रुः हिंसायाम् इति वर्तते। तृडः वृडः इत्यादौ ऋकारस्य दीर्घः स्यात्। तत् कथम् इत्युक्ते तत्र पश्यन्तु किं भवति इत्युक्ते तृः धातोः तप्रत्ययः भवति। तथा च तृः ता इत्यवस्थायां हस्य होडः इति ढत्वं भवति, तृढ ता इति भवति। तकारस्य पुनः धत्वं भवति, महाप्राणधकारः जशस्ततोर्दोर्धः इति धत्वं भवति, धत्वे कृते तदा तृढ धा इति भवति। अनन्तरं धकारस्य ष्टुत्वेन पुनः डत्वं भवति, तथा च ढत्वे कृते किं भवति, तदा तृढ ढा इति भवति। तत्र डोढे लोपः इति सूत्रेण तत्र पूर्वडकारस्य लोपः भवति, तदा तृडः इत्यस्ति। तत्र डकारस्य लोपनिमित्तः डकारः परे वर्तते, अतः पूर्वस्य अचः दीर्घः इत्युक्ते किं स्यात् तर्हि, अत्रापि विद्यमान तृ इत्यत्र विद्यमान ऋकारस्यापि दीर्घः स्यात्, तथा च तृडः इति अनिष्टरूपं सञ्जायेत। तन्निवारणार्थम्
अत्र किं कृतं वर्तते इत्युक्ते अत्र अण् इति अण्पदग्रहणं कृतम् अणः इत्युक्तवन्तः पूर्वस्य अणः दीर्घः इति इदानीं तत्र अणः इत्युक्ते ऐवुण् इत्येव भवति न तु परणकारः भवति लण् इत्यत्र विद्यमानणकारः न भवति अतः अत्र अणः इत्युक्ते अकार इकार उकार उकाराणां कृते दीर्घः भवति न तु ऋकारस्य अतः तत्र निवार्यते इत्यभिप्रायः अवगतं वा अवगतम् एवम् अनन्तरं पुनः अयं प्रश्नः करोति अर्थात् भवतामपि मनसि एषः जिज्ञासा जायते अस्मिन् सूत्रे ड्रलोपे इति सप्तमी विभक्तिः वर्तते तत्र ड्रलोपे इति सप्तमी वर्तते खलु तथा च सप्तमी वर्तते चेत् तदा तस्मिन्निति निर्दिष्टे पूर्वस्य इति सूत्रेणैव पूर्वस्य अणः दीर्घः भवति इति वक्तुं शक्यते एवं खलु अनेनैव अर्थात् सप्तमी निर्देशः कृतः वर्तते तत्र पूर्वस्य इति पदग्रहणं किमर्थं क्रियते पूर्वपदग्रहणं मास्तु कुतः इत्युक्ते तत्र ड्रलोपे पूर्वस्य दीर्घोणः इत्यत्र ड्रलोपे इति सप्तमी विद्यते सप्तमी विद्यते चेत् तस्मिन् इति निर्दिष्टे पूर्वस्य इत्यत्र सप्तमी निर्देशने विधीयमानं कार्यं वर्णान्तरेण अभवेत् तस्य पूर्वस्य बोध्यम् इति तेनैव अर्थात् तया परिभाषया एव तत्र पूर्वस्य इति लब्धे पूर्वस्य अणः दीर्घः भवितुम् अर्हति इति वक्तुं शक्यते अतः सूत्रे पुनः पूर्वस्य अणः अर्थात् ड्रलोपे पूर्वस्य दीर्घोणः इत्यत्र पूर्वस्य इति पदस्य ग्रहणं किमर्थं कृतम् इति प्रश्नः अस्यां जिज्ञासायाम् अत्र कौमुदीकारः एवं वदति भोः पूर्वग्रहणम् अनुत्तरपदेपि पूर्वमात्रस्यैव दीर्घार्थम् इति पूर्वग्रहणम् अनुत्तरपदेपि पूर्वमात्रस्यैव दीर्घार्थम् इति अत्र किञ्चित् सूत्रम् अर्थात् ड्रलोपे पूर्वस्य दीर्घोणः इति सूत्रात् पूर्वं कतिपयसूत्रेषु पूर्वं किञ्चित् सूत्रं वर्तते तत्सूत्रं किमित्युक्ते तत्सूत्रं वर्तते अलुगुत्तरपदे इति सूत्रं वर्तते अलुगुत्तरपदे इत्यत्र उत्तरपदे इति अनुवृत्तिः भवति अधिकारसूत्रं वर्तते तथा च तत्र कतिपयसूत्रेषु अनुवृत्तिः संजातं वर्तते इदं पदम् अनुत्तरपदे इति तथा च अत्रापि ड्रलोपे पूर्वस्य इत्यत्रापि तत्सूत्रात् अनुत्तरपदे इति तस्यापि किं स्यात् अनुवृत्तिः स्यात् यदि तस्य अनुवृत्तिः भवति तदा किं भवति इत्युक्ते एवं सूत्रार्थः भवति अर्थात् ड्रलोपे पूर्वस्य दीर्घोणः इत्यत्रापि पूर्वस्य इति पदं त्यज्यतां तदा अलुगुत्तरपदे इति उत्तरपदे इति लभ्यते तथा च तत्र उत्तरपदस्थयोः ड्रलोपनिमित्तभूत ढकाररेपयोः परयोः पूर्वपदस्य अणः दीर्घः स्यात् इति सूत्रार्थः जायते इदानीम् अर्थात् ड्रलोपयोः ड्रलोप इत्युक्ते ढकारे रेपात्मके परे तदेव उच्यते ड्रलोपनिमित्तभूत ढकाररेफयोः परयोः उत्तरपदस्थयोः अर्थात् तादृशरेफा एवं ढकारः उत्तरपदे भवितव्यः तदा पूर्वस्य अणः दीर्घः इति सूत्रार्थः संजायेत यदि एवं सूत्रार्थः जायेत तर्हि किं स्यात् निरक्तम् इत्यस्ति निरक्तम् इति निरक्तं तत्र एवं दुरुरक्तम् इति तत्र निरु इत्यत्र रोरि इति सूत्रेण रेपस्य लोपः भवति तदा निरक्तम् इत्यत्र रक्तम् इत्यत्र तावत् रेपः विद्यते उत्तरपदे विद्यते रक्तम् इति किञ्चित् पदं तथा च उत्तरपदे विद्यते रेपः अतः तत्र किं स्यात् पूर्वस्य अणः दीर्घः भवति चेत् नीरक्तं धूरक्तम् इत्यादि रूपाणि भवन्ति परन्तु अजर्गाः इति रूपं न सिद्ध्यति इत्यर्थः अजर्गाः इति एवं लीडः इति रूपं न भवति
कुतः कस्मात् कारणात् इत्युक्ते अत्र अजर्गाः इति रूपं कथं भवति इति किञ्चित् पश्यन्तु। तत्र यद्यपि धातुः वर्तते गृधु अभिकाङ्क्षायाम् इति, गृधु महाप्राणधकारः, प्रथमः गकारः अल्पप्राणः, तत् अनन्तरं ऋकारः वर्तते गृधु इति। गृधु इत्यत्र उकारः दकारोत्तर उकारः उच्चारणार्थः, तथा च तस्य गृधु इति तिष्ठति। तत्र यङ्लुङन्तप्रक्रिया वर्तते। अत्र यङ्लुङन्तप्रक्रिया, यङ्लुङन्तप्रक्रियायां यङ् इति प्रत्ययः कश्चन भवति, तस्य लोपः अपि भवति। यदा लोपः भवति तदा किं भवति इत्युक्ते गृधु इत्यत्र तत्र द्वित्वं भवति, द्वित्वं भवति। लिटि धातोः अनभ्यासस्य इति तत्र लिटि परे भवति, एवं यङ् लुकि अपि भवति द्वित्वं। तथा च द्वित्वे कृते तत्र किं भवति गृधु गृधु इति भवति, गृधु गृधु इति। गृधु गृधु इत्यवस्थायां तत्र अभ्यासस्य ऋक् इति आगमः भवति। ऋक् आगमः अनन्तरं किं भवति तत्र जगृद् इति भवति, जर्गृद् जर्गृद् इति रूपं सिद्ध्यति। तत्र प्रक्रिया तावत् तत्र व्याख्याने विद्यते, अवश्यं चेत् तत् पश्यन्तु, नो चेत् अहं वदामि यावद् वक्तव्यमिति वदामि, तावद् उच्यते चेत् अलम्। अनन्तरं तत्र जर्गृद् इत्यवस्थायां सनाद्यन्ताः धातवः इति सूत्रेण धातुसंज्ञा भवति। अनन्तरं लङ्लकारे मध्यमपुरुष एकवचने सिप् इति प्रत्ययः भवति। सिप् प्रत्यये पकारस्य अनुबन्धलोपः भवति। अट् इति आगमः भवति, लुङ् लङ् लुङ्षु अडुदात्तः इति। तथा च अट् आगमे कृते तदा किं भवति इत्युक्ते अजर्गृधु सि इत्यस्ति। सि इत्यत्र सकारोत्तर इकारः इतश्च इति सूत्रेण लुप्तः भवति, तथा अजर्गृधु स इति भवति। अनन्तरं स इत्यस्यापि लोपः भवति, हल्न्याभ्यो दीर्घात् सुतिस्य पृक्तं हल् इति। तथा च तस्य लोपे सति किं भवति अजर्गृधु इति भवति। अजर्गृद् इत्यवस्थायां सलोपे तथा तस्य धकारस्य गकारस्य भष्भावेन महाप्राणघकारः भवति, भष् भवति। तथा च भष्भावेन घकारे कृते तदा तस्य धकारस्य जष्ट्वेन अल्पप्राणदकारः भवति। तथा च किं भवति तदा इत्युक्ते अजर्घ ध इत्यत्र महाप्राणः दकारः गत्वा ध इति अल्पप्राणः तिष्ठति। तथा च अजर्गद् इति भवति। अजर्गद् द इत्यत्र भवतां पूर्वम् उक्तं सर्वम् अपि विस्मृतं चेदपि नास्ति हानिः। इदानीं वदामि खलु, तस्य तु स्मरणं भवितव्यमेव। इदानीम् अजर्गर्द् इत्यस्ति, अजर्गर् इति अजर्गर्द् इत्यस्ति। एतादृश अवस्थायां दश्च इति सूत्रं वर्तते। दश्च इति सूत्रेण दकारस्य ऋत्वं विधीयते, दकारस्य ऋत्वं विधीयते दश्च इति सूत्रेण। तथा च ऋत्वे कृते अनुबन्धलोपे सति अजर्गर् ऋ इति भवति, अजर्गर् ऋ इति। अजर्गर् ऋ इत्यवस्थायां तत्र अजर्गर् इत्यत्र विद्यमान पूर्वरेपस्य ऋ इति रेपः परे विद्यते इति कृत्वा प्रथमस्य रेपस्य लोपः भवति रोरि इति सूत्रेण। तथा च अजर्गर् अजर्ग ऋ इति भवति, अजर्ग ऋ इति, अजर्ग ऋ। तदा अजर्ग ऋ इत्यवस्थायां ऋ इति रेफलोपनिमित्तीभूत रेपः परे वर्तते इति कृत्वा पूर्वस्य अणः अजर्गा इत्यत्र विद्यमान गकारोत्तर अकारस्य दीर्घः भवति, तदा अजर्गा ऋ इति भवति। ऋत्वस्य विसर्गे सति अजर्गाः इति रूपं सिद्ध्यति। एवञ्च भवतां कृते एतदावश्यकम्, अजर्गर्द् इति स्थिते तदा दश्च इति सूत्रेण ऋत्वं भवति। ऋत्वे कृते अजर्गर् ऋ इति भवति। रोरि इति पुनः पूर्वरेपस्य लोपे अजर्ग ऋ इति भवति।
रो रेफलोपनिमित्तीभूत रेपे परे भवति परे भवति चेत् पूर्वस्य अणः दीर्घः भवति इति कृत्वा अजर्गार् विसर्गः भवति अजर्गाः इति रूपं सिद्ध्यति यद्यपि परन्तु अत्र यदि उत्तरपदे इति अनुवृत्तिः स्यात् तत्र अर्थात् पूर्वस्य इति पदम् अत्र नास्ति चेत् तत्र किं भवति इत्युक्ते अत्र दीर्घः न भवति अजर्गाः इत्यत्र कुतः इत्युक्ते उत्तरपदे रेफे परे इति परन्तु उत्तरपदे रेपे परे इति यदि व्याख्यानं क्रियते तत्र अजर्ग ऋ इत्यत्र ऋ इति न पदं नास्ति तत्र उत्तरपदे भवति चेत् तदा पूर्वस्य अणः दीर्घः इति उच्यते चेत् तदा पूर्वस्य दीर्घः न भवति अतः तत्रापि दीर्घार्थं पूर्वस्य इति कृतम् इदानीं पूर्वस्य इत्युक्तत्वात् तत्र अलुगुत्तरपदे इति सूत्रेण उत्तरपदे इति न अनुवर्तते तत्रैव अर्थात् अत्रैव सूत्रे पूर्वस्य इति वर्तते अतः पूर्वस्य इति सत्वात् अर्थात् यद्यपि ड्रलोपे इति सप्तमी निर्देशेणैव पूर्वस्य इति लभ्यते तथापि अत्र पूर्वस्य इति पदं दत्तं चेत् व्यर्थं सत् कञ्चिदर्थं ज्ञापयति किं ज्ञापयति इत्युक्ते अलुगुत्तरपदे इति सूत्रात् उत्तरपदे इति नानुवर्तते तथा च उत्तरे रेफे पदं वा भवतु अपदं वा भवतु तत्र रेपलोपनिमित्तीभूतरेपः भवति चेत् परे तदा पूर्वस्य अणः दीर्घः भवति इति सूत्रार्थः सम्पद्यते तथा च तत्र अजर्गर् इत्यत्र दीर्घः भवति तथा च विसर्गः भवति अजर्गाः इति रूपं भवति एवमेव लीडः इत्यस्ति लीडः इत्यत्रापि तत्र लिह् इति धातुः लिह् धातोः किं भवति इत्युक्ते लिह् धातोः तत्र तप्रत्ययः भवति तप्रत्यये सति लिह् ता इत्यवस्थायां तत्र होडः इति ढत्वं भवति लिढ् ता तकारस्य धकारः जशस्ततोर्दोर्धः इति धकारस्य ष्टुत्वेन ढकारः भवति तथा च लिढ् ढा इत्यवस्थायां ढोडे लोपः इति ढकारस्य ढकारे परे पूर्वस्य ढकारस्य लोपः तथा च लोपे कृते ली ढा इत्यस्ति तत्रापि इदानीं दीर्घः भवितव्यः लीढ इति परन्तु दीर्घः न स्यात् कुतः उत्तरपदे इति अनुवृत्तिः भवति चेत् उत्तरं ढकारः प्रत्ययः वर्तते न तु पदम् अतः तत्रापि दीर्घः न स्यात् तत्र दीर्घार्थं किमुक्तवन्तः अत्र पूर्वस्य इत्युक्तवन्तः तथा च इदानीं अत्र उत्तरपदे इति नानुवर्तते उत्तरं पदं वा भवतु अपदं वा भवतु तदा पूर्वस्य अणः दीर्घः भवति इति अभिप्रायः भवति इति अवगतं वा भोः अवगतम् अनन्तरं किञ्चित् अनन्तरं तत्र अपरम् उदाहरणं दीयते इदानीं मनस् रतः इत्यस्ति एवं मनस् रतः इति मनस् रतः इत्यत्र तत्र मनस् इत्यत्र विद्यमान सकारस्य सशयुषोरुः इति ऋत्वं भवति ऋत्वे कृते अनन्तरं किं भवति मनर् रतः तत्र रोरि इति सूत्रेण इदानीं लोपः भवति चेत् लोपस्य अवकाशः विद्यते अत्र रोरि इति रेपस्य रेपे परे लोपः इति अत्र अवकाशः विद्यते एवमेव हशिच इति सूत्रेण उत्वस्यापि अवकाशः विद्यते तथा च इदानीं किं सूत्रं प्रवर्तते अत्र हशिच इति उत्वं भवति वा कुतः मनस् इत्यत्र अवर्णात् परे रोः उत्वं स्यात् हशि परे इति वक्ति अत्र रेपस्य रेपे परे लोपः इति वक्ति तथा च अस्यापि अवकाशः विद्यते एवमेव तस्य हशिच इति सूत्रस्यापि अवकाशः विद्यते तथा च अत्र किं सूत्रम् आगच्छति इति प्रश्नः एवं खलु रोरि इत्यनेन रलोपे प्राप्ते च इदं सूत्रं प्रस्तुतं वर्तते अर्थात् हशिच इति सूत्रं हशिच इति भवति इत्युक्ते रोरि इत्यस्यापि अवकाशः विद्यते अतः तत्र किं सूत्रं प्रवर्तते
इति प्रश्ने कृते तत्र इदं सूत्रं प्रवर्तते विप्रतिषेधे परं कार्यम् इति। विप्रतिषेधे परं कार्यम् इति अर्थात् विप्रतिषेधे परं कार्यम् अस्य सूत्रस्य अर्थः भवति विप्रतिषेधे परं कार्यं स्यात् इति। इदं सूत्रम् अवलम्ब्य नैकविधाः विचाराः कृताः अन्यत्र भवतु नाम अत्र एतावदेव पश्यामः सूत्रे अत्र विप्रतिषेधशब्दः प्रयुक्तः वर्तते। विप्रतिषेधे परं कार्यम् इति त्रिपदात्मकं सूत्रम्। अत्र विप्रतिषेधे इति सप्तम्यन्तं पदं, परम् इति प्रथमान्तं, कार्यम् इति प्रथमान्तं पदं वर्तते। तथा च सूत्रे अत्र विप्रतिषेधशब्दः प्रयुक्तः वर्तते। तस्य का व्युत्पत्तिः, कश्च अर्थः इत्यत्र विप्रति उपसर्गद्वयपूर्वकात् तत्र सिधुधातोः घञ् प्रत्ययः भवति, विप्रतिषेधः इति रूपं सिद्ध्यति। तत्र विप्रतिषेधः इत्यस्य अर्थः एवं भवति, सिधुधातोः घञ् प्रत्यये विप्रतिषेधशब्दस्य यस्य अर्थः अर्थात् परस्परविरोधः इत्यर्थः। तथा च परस्परविरोधे सति इति सूत्रार्थः, परस्परविरोधे सति एवं सूत्रार्थः भवति। परस्परविरोधे सति परं कार्यं स्यात् इति सूत्रार्थः सम्पद्यते। अत्र पुनः एका जिज्ञासा जायते, यत् कयोः परस्परविरोधे परं कार्यं भवति, परस्परविरोधे परं कार्यं भवति, परन्तु कयोः परस्परविरोधे इति जिज्ञासायां तत्र उच्यते तुल्यबलयोः इति। तुल्यबलयोः शास्त्रयोः विरोधे सति परं कार्यं स्यात् इति। अत्र तुल्यबलयोः इति उच्यते। परस्परविरोधः इत्युक्तं, परन्तु कयोः इति जिज्ञासा जायते, जिज्ञासा शान्त्यर्थं तत्र तुल्यबलयोः इति वक्तव्यं भवति इत्यभिप्रायः। तत्र तुल्यबलयोः इत्युक्ते अत्र तुल्यबलविरोधे सति परं कार्यं स्यात् इति। तत्र को नाम तुल्यबलविरोधः इति पुनः जिज्ञासा जायते। अत्र वक्ति द्वयोः शास्त्रयोः क्वचिल्लब्ध अवकाशयोः एकत्र प्रयोगे युगपदसम्भवी स्वकार्यसमर्पणञ्च सह तुल्यबलविरोधः इति। अर्थात् स्वस्वलक्ष्येषु, लक्षणं नाम सूत्रं, लक्ष्यं नाम उदाहरणं, सूत्रस्य उदाहरणम्। अर्थात् स्वस्वलक्ष्येषु चरितार्थयोः द्वयोः सूत्रयोः कस्मिंश्चित् एकस्मिन् लक्ष्ये युगपत् असंभवरूप स्वस्वकार्यस्य समर्पणम् अर्थात् प्राप्तिः भवति चेत् सः तुल्यबलविरोधः इति भवति। अत्र एवम् अभिप्रायः भवति। अर्थात् पश्यन्तु, इदानीम् अत्रैव उदाहरणं पश्यामः। यद्यपि हषि च इति सूत्रस्य अवकाशः कुत्र विद्यते इत्युक्ते शिवो वन्द्यः इत्यत्र अवकाशः विद्यते। शिवर् वन्द्यः इत्यत्र अत्र हषि च इति सूत्रेण उत्वं भवति शिवो वन्द्यः इति रूपं, गुणः आगत्य शिवो वन्द्यः इति रूपं भवति। एवमेव रोरि इति सूत्रस्य कुत्र अवकाशः विद्यते इत्युक्ते पुनर्रमते इत्यत्र अवकाशः विद्यते। तथा च अयम् अभिप्रायः स्वस्वलक्ष्येषु चरितार्थयोः, अर्थात् पुनर्रमते इत्यत्र हषि च इति सूत्रस्य अवकाशः नास्ति, रोरि इति सूत्रस्य अवकाशः सम्पन्नः वर्तते, चरितार्थः लब्धप्रयोजनकः। एवमेव शिवो वन्द्यः इत्यत्र तावत् अस्य सूत्रस्य अर्थात् शिवरुवन्द्यः इत्यवस्थायां रोरि इति सूत्रस्य अवकाशः नास्ति, तत्र हषि च इति सूत्रं लब्धप्रयोजनकं वर्तते। तथा च लब्धप्रयोजनकयोः एकस्मिन् लक्ष्ये इत्युक्ते मनर्रतः इत्यवस्थायाम् अत्र युगपत् अर्थात् रोरि इति सूत्रमपि प्रवृत्तम्, एवमेव हषि च इति सूत्रमपि प्रवृत्तं वर्तते। तदा असंभवरूप स्वस्वकार्यस्य समर्पणम् अर्थात् स्वकार्यं किं, रोरि इति सूत्रस्य लोपकार्यं, हषि च इति सूत्रस्य उत्वकार्यम्, उभयमपि अत्र प्रवर्तितुं न शक्यते।
उभयमपि अत्र प्रवर्तनं कर्तुं न शक्नुमः तत्र कुतः इत्युक्ते तुल्यबलविरोधः वर्तते अपवादः इत्यपि वक्तुं न शक्यते कुतः इत्युक्ते अस्य सूत्रस्य हषि च इति सूत्रस्य शिवो वन्द्यः इत्यत्र अवकाशः सम्पन्नः वर्तते अस्य तु पुनर्रमते इत्यत्र अवकाशः सम्पन्नः विद्यते तथा च अपवादः इत्यपि वक्तुं न शक्यते अतः अत्र तुल्यबलविरोधः सम्पन्नः वर्तते तदा किं कार्यं भवति इति प्रश्ने तदा उक्तं विप्रतिषेधे परं कार्यम् इति अत्र यत्र तुल्यबलविरोधः भवति तत्र परं कार्यं स्यात् इति रेपलोपे प्राप्ते एवञ्च अत्र रेपस्य लोपः परं कार्यं नाम रोरि इति सूत्रमेव परकार्यं भवति रोरि इति सूत्रमेव हषि च इति सूत्रं तु परकार्यं न भवति तस्मादपि रोरि इति सूत्रमेव परं वर्तते अतः तत्र संख्याम् इत्यादिकं पश्यन्तु अनन्तरं तथा च रोरि इति सूत्रेण रेफलोपे प्राप्ते तत्र रेपस्य लोपः भवतु नाम परन्तु पूर्वसूत्रं किं वर्तते हषि च इति सूत्रं वर्तते परसूत्रं किं वर्तते रोरि इति सूत्रं विद्यते तथा च तत्रापि पूर्वत्रा सिद्धम् इति त्रिपाद्यामपि पूर्वं प्रति परं शास्त्रम् असिद्धम् अर्थात् पूर्वं प्रति परं शास्त्रं हषि च इति सूत्रस्य रोरि इति सूत्रं वर्तते इति ज्ञानमेव नास्ति तस्य तथा च असिद्धं वर्तते तथा च तत्सूत्रं किं जानाति तत्र ऋत्वमेव विद्यते इति जानाति ऋत्वमेव विद्यते इति कृत्वा तत्र पुनः उत्वम् आगत्य तत्र किं भवति मन उ रतः इति भवति अनन्तरं गुणः भवति चेत् मनोरथः इति रूपं सिद्ध्यति इत्यभिप्रायः अवगतं भोः अवगतं खलु भवतु अत्र एकदा वाक्यं पठामि अहं यत्र कुत्रापि सन्देहः वर्तते चेत् पृच्छन्तु अत्र रोरि रेफस्य रेपे परे लोपः स्यात् अनन्तरं ढलोपे पूर्वस्य दीर्घोणः ढरेपौ लोपयति इति तथा तस्मिन् वर्णे अर्थात् ढकारे रेपात्मके परे पूर्वस्य अणः दीर्घः स्यात् उदाहरणं पुनारमते हरिरम्यः शम्भुराजते अणः किं तृडः वृडः अत्र तृः हिंसायां वृः उद्यमने इति धातुः तत्रापि अणः अर्थात् प्रश्नः एवं कर्तव्यः दीर्घः इति पददानादेव अचश्च इति सूत्रेण अचः दीर्घः इति सम्पद्यते किमर्थम् इत्युक्ते यदि अचः दीर्घः इति स्यात् तर्हि तृडः इत्यत्रापि ऋकारस्य दीर्घः स्यात् तन्मा भूदित्येतदर्थम् अणः इति अनन्तरं पूर्वग्रहणं पूर्वस्य इति किमर्थं कुतः ढ्रलोपे इति सप्तम्यन्तपददानादेव तस्मिन् इति निर्दिष्टे इति परिभाषया एव पूर्वस्य इति लभ्यते किमर्थम् इति चेत् पूर्वग्रहणम् अनुत्तरपदेपि पूर्वमात्रस्यैव दीर्घार्थम् अर्थात् अनुत्तर यदि अत्र पूर्वस्य इति न वदामः तर्हि किं स्यात् अनुत्तरपदे इत्यस्य अनुवृत्तिः भवति अनुत्तरपदे इति भवति चेत् तदा उत्तरपदे इति अलुगुत्तरपदे इत्यनेन उत्तरपदे इति भवति उत्तरपदे इति इत्यस्य अनुवृत्तिः भवति चेत् तदा उत्तरपदे सति पूर्वस्य दीर्घः इति परन्तु अजर्गाः इत्यत्र अजर्गर् ऋ इत्यवस्थायां लोपः भवति तत्र उत्तरं पदं नास्ति तत्र दीर्घः न स्यात् एवं लीडः इत्यत्रापि दीर्घः न स्यात् इत्यभिप्रायः एवं मनसु रतः इत्यत्र ऋत्वे कृते हषि च इति उत्वे रोरि इति रेफलोपे च प्राप्ते अर्थात् उभयमपि सूत्रं प्राप्तं तत्र किं भवति किं सूत्रेण किं कार्यं भवति इति चेत् विप्रतिषेधे परं कार्यं तुल्यबलविरोधे सति परं कार्यं स्यात् इति रेफलोपे प्राप्ते रोरि इत्येव सूत्रं परसूत्रं रेफलोपे प्राप्ते तत्र वक्ति पूर्वत्रा सिद्धम् अर्थात् पूर्वत्रा सिद्धम् इति असिद्धत्वात् इति रोरि इत्यस्य असिद्धत्वात् उत्वमेव आगत्य मनोरथः इति रूपं सिद्ध्यति इत्यभिप्रायः अवगतं वा भवतु आर्यन् महोदय अवगतम् अवगतं तर्हि श्वः यदि पाठं कुर्मः चेत् इदं सन्धिप्रकरणं समाप्यते अर्थात् स्वादिसन्धिप्रकरणं समाप्तं भवति
इतोपि सूत्रद्वयं वर्तते इति मन्ये। एवं सूत्रद्वयमेव वर्तते तत्र। श्वः आगच्छन्तु सार्धसप्तवादने। श्वः पाठः भवति चेत् अनन्तरम् एकसप्ताहपर्यन्तं मम पाठः न भवति। एवं वा? भवतु। व्यासाय भवनाशाय श्रीशाय गुणनाशये विद्याय शुद्धविद्याय मध्वाय च नमो नमः। तपस्वाध्याय शुश्रूषा कृष्णपूजार्थं मुनिं विश्वे संस्कृतं वन्दे परिव्राट् चक्रवर्तिनं। भवतु। मानसः नास्ति वा? दिनाचार्य अद्य तस्य प्रातः एव दशानारूपं वर्तते। एवम् भवतु।